ओम श्रौत्रार्हन्ति जने पुण्यैर्महर्षिभिर्हरिवं तोष्टुयमानोऽप्यगुणो विभ्रुविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते स्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् प्रकरणे आदौ तावत् स्त्रिय आच्छादने इति धातुः पठितः। अत्रैव विशेषः कश्चन पठितः, ऋतश्च संयोगादेः इति। ऋदन्तात् संयोगादेः परयोः लिङ्सिचोः इडुवा स्यात् तङि इति अस्य सूत्रस्य अर्थः दृष्टः। अतः तत्र स्तरिशिष्ट, स्त्रिशिष्ट, अस्तरिष्ट, अस्त्रुता इत्यादिषु प्रयोगेषु अस्माभिः विशेषः दृष्टः। ततः कृञहिंसायाम् इति धातुः अन्यः कश्चन अस्माभिः पठितः। तस्य कृणोति कृणुते चकार चकर्थ चक्रे क्रियात् कृषीष्ट अकार्षित कृता इत्यादीनि मूले प्रदत्तानि रूपाणि पुरस्कृत्य विशेषः दृष्टः। ततः उरुञ् वर्णे इति धातुः पठितः। अत्र लिटि मध्यमपुरुषस्य एकवचने इडागमः भवति इत्येतदर्थं तत्र बभूथा ततन्थ जगृम्भवर्धेदनिगमे इति सूत्रम् अस्माभिः पठितम्। येषां वेदे इडभावः निपात्यते तेन भाषायां थलि इट् इत्युक्तम्। अतः भाषायां तत्र इडागमः ववरिथ इति रूपं तत्र इडागमयुक्तं रूपं तत्र साधितम्। ततः वब्रुव, वब्रुवहे, वरिता, वरीता इत्यादीनि रूपाणि मूले प्रदत्तानि पुरस्कृत्य अन्यानि अपि रूपाणि अस्माभिः अत्र साधितानि। ततः लिङ्सिचोरात्मनेपदेषु इति कश्चन विशेषः पठितः। वृङ् वृङ्भ्यां रुदन्ताच्च परयोः लिङ्सिचोः इड्वा स्यात् इति अर्थः दृष्टः। तत्रैव सूत्रान्तरं नलिनी इत्यपि दृष्टं। वृतः लिङः इट्, लिङः इटः दीर्घः न स्यात् इति तत्र पठितम्। वरिशिष्ट, वृशिष्ट, अवारीत, अवरिष्ट, अवरीष्ट, अवृता इत्यादीनि अन्यानि अपि रूपाणि अस्माभिः वृञधातोः विशेषतया दृष्टानि, विशेषविधानं पुरस्कृत्य दृष्टानि, उक्तानि। तदनन्तरं तत्र अत्रैव नलिनी इति सूत्रमपि पठितं खलु, सत्यं। नाम वृतः लिङः इटः दीर्घः न स्यात्। अस्तु, स्मृतमिदं। ततश्च धुञ्यकम्पने इति ञित्सु अत्र कश्चन धातुः अन्तिमः पठितः, नाम क्रमेण पठ्यमानेषु ञित्सु। अतः तत्र धुनोति धुनुते, अधौषीत् अधौष्यत् इत्यादीनि रूपाणि साधितानि। अयं दीर्घान्तो भवति इति केषाञ्चन मतम्। अतः धुनोति धुनोते, धूनोति धूनुते इत्यादीनि अन्यानि अपि रूपाणि तत्र अस्माभिः साधितानि इति केचन विशेषाः तत्र अस्माभिः पठिताः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः च इत्थमासन्। अवारीदिति लुङि परस्मैपदे सिचि वृद्धिः, अवारिष्टाम् अवारिषुः, सिचि च परस्मैपदेषु इति निषेधादिह। वृतो वा इति न दीर्घः, लुङस्तङि सिचि
अतिचौरात्मनेपदेषु इति इटपक्षे वृतो वा दीर्घविकल्पं त्वा अवरिष्ट अवरिष्ट इति अवृतेति इडभावपक्षे ह्रस्वागङ्गादिचोलोपः ध्वनिकम्पने इति ह्रस्वान्तोयनिट् श्रूयः इव रूपाणि दीर्घान्तो व्ययमित्यादि व्यक्तं व्यक्तं नाम इति सम्पन्नम् इति नाम विशेषेण तत्र उक्तम् अस्ति इति व्यक्तं वर्तते नाम स्पष्टं वर्तते इति भावः। अस्तु इति तत्र अस्मत्क्रमे द्वितीयः पाठः स्वादिप्रकरणस्य सम्पन्नः अभूत्। अधुना तावत् स्वादिप्रकरणस्य अस्य तृतीयः पाठः अस्माकं क्रमे तत्र आरब्धो भवति। तत्र अग्रे गच्छामश्चेत् मूले अपि व्याख्यायामपि उच्यते अथ परस्मैपदिनः व्याख्याता कथयति अथ परस्मैपदिनः इति। तत्र मूले उच्यते तुदु उपदापे इति अयं धातुः ट्वित् अस्ति। ट्वित् करणं तु ट्वितो थुचु इत्याद्यर्थम्। तुदु उपतापे इत्यस्य तत्र लटः एकं रूपं मूले प्रदत्तं वर्तते दुनोति इति। समीचीनम्। अन्यानि रूपाणि अस्माभिः वक्तव्यानि सन्ति। व्याख्याता तु अग्रे कथयति राधसाध संसिद्धौ इत्येतत्पर्यन्ताः इत्यर्थः। अग्रे राधसाध संसिद्धौ इति साध इति 63-12-शततमः धातुः एकः पठिष्यते। तावत् पर्यन्तम् एते परस्मैपदिनः कतिपये धातवः सन्ति। पुनः कतिपये आत्मनेपदिनः पठिष्यन्ते। ततश्च पुनः कतिपये परस्मैपदिनः धातवः गणान्तं यावत् पठिष्यन्ते। एवञ्च तुदु इत्यस्य धातोः तत्र लटि प्रथमपुरुषे दुनोति दुनुतः दुन्वन्ति दुनोषि दुनुथः दुनुथा दुनोमि दुनुवः दुन्वः दुनूमः दुन्मः लोपश्चास्यान्नगरस्यान्मो इति स्मर्तव्यम्। सम्यक्। ततः लिटि नैव सत्यं लिट् लकारः अत्र तु आत्मनेपदत्तं नास्ति। इतः पूर्वम् उभयपदीनि रूपाणि वक्तव्यानि भवन्ति स्म खलु। अत्र तथा नास्ति। लिटि परस्मैपदे दुदाव दुदुवतुः दुदुवुः ततश्च दुदुविथ दुदोथ दुदुवथुः दुदुव दुदाव दुदुव दुदुविव दुदुविम इमानि रूपाणि लिटि लुटि दोता दोतारौ दोतारः अनिटय अयं धातुः। दोतासि दोतास्थः दोतास्थ दोतास्मि दोतास्वः दोतास्मः। ततः लृट् लकारे तत्र रूपाणि दोष्यति दोष्यतः दोष्यन्ति दोष्यसि दोष्यथः दोष्यथः दोष्यामि दोष्यावः दोष्यामः। लोटि दुनुतात् दुनोतु दुनुतान् दुन्वन्तु दुनुतात् नैव दुनु दुनुतात् दुनुतं दुनुता दुनवानि दुनवाव दुनवाम। लङि अदुनोत् अदुनुताम् अदुन्वन् अदुनोः अदुनुतम् अदुनुता अदुनवम् अदुनुव अदुन्व अदुनुम अदुन्म इति इमानि रूपाणि भवन्ति। लोपश्चास्यान्नगरस्यान्मो इति अत्रापि तत्र तत्र सत्सु निमित्तेषु स्मर्तव्यं सूत्रम्।
दुनुयातां दुनुयुः दुनुयाः दुनुयातं दुनुयाता दुनुयां दुनुयाव दुनुयाम आशीर्लिङ्गि दूयात् दूयास्तां दूयासुः दूयाः दूयास्तं दूयास्ता दूयासं दूयास्व दूयास्म लुङि अदौषीत् अदौष्टाम् अदौषुः अदौषीः अदौष्टम् अदौष्ट अदौषम् अदौष्व अदौष्म लृङि अदोष्यत् अदोष्यताम् अदोष्यन् अदोष्यः अदोष्यतम् अदोष्यत अदोष्यम् अदोष्याव अदोष्याम इति इमानि भवन्ति तत्र रूपाणि। व्याख्याता कथयति टुदु उपताप इत्यारभ्य स्मृ इत्येके इत्येतत्पर्यन्ताः धातवः ह्रस्वन्ताः इति एवं खलु ह्रस्वान्त नाम ह्रस्वस्वरः एव अत्र अन्ते वर्तते। भवतु अग्रे अग्रिमः धातुः भवति हि गतौ गत्यर्थकः धातुः भवति वृद्धौ च वृद्ध्यर्थकः अपि अयं धातुः भवति। गत्यर्थे सकर्मकत्वम् अस्य वृद्ध्यर्थे च अकर्मकत्वम् अस्य स्यात् इति अहं चिन्तयामि। अस्तु तत्र हिनोति इति रूपम् इत्यादीनि रूपाणि अस्माभिः वक्तव्यानि सन्ति परन्तु एतद्धातुसम्बद्धः णत्वविशेषः यः वर्तते तं विशेषम् अत्रैव कथयन्नस्ति ग्रन्थकारः। तत्र सूत्रम् अग्रे उच्यमानं वर्तते प्रणीहोति इति रूपे णत्वसाधनाय हिनुमीना इत्यस्ति। अत्र इतः पूर्वं व्याख्याता किं कथयति प्रणीहोति इत्यत्र भिन्नपदत्वात् णत्वे अप्राप्ते आह हिनुमीना कथयति हिनुमीना इत्यनयोः द्वन्द्वात् षष्ठी द्विवचनस्य आर्षो लघु इति हिनुश्च मीनाश्च हिनुमीनौ तयोः हिनुमीनयोः इति वक्तव्यं वस्तुतः तथापि तथा नोक्तं हिनुमीना हिनुमीना इत्येव उक्तम् एवं खलु। परन्तु तत्र उच्यते तर्हि कथमत्र षष्ठी द्विवचनं नाम हिनुमीनयोः इति षष्ठी द्विवचनं कुतो न श्रूयते इति चेत् आर्षः लुकु अत्र उच्यते अतः न श्रूयते इति भावः। अग्रे कथयति रसाभ्यां नोणः समानपदे इत्यतः रसाभ्यां नोणः इत्यनो वर्तते उपसर्गादसमासेऽपि इत्यतः उपसर्गादिति च तदाह उपसर्गस्थातिथि सूत्रार्थः द्रष्टव्यः। उपसर्गस्थान्निमित्तात् परस्य एतयोः नाम हिनु हि नु मीना हिनु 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 नाम तदेव नु इति विकरणस्य निर्देशः अस्ति नु इति मीना इत्यत्र प्रायः श्ना इति विकरणस्य निर्देशः अस्ति वा इति भाति। अस्तु पश्यामः। तत्र प्रहिणोति इति रूपं साध्यते। हिनोति इति तु साधितं खलु अस्माभिः। अतः प्र इत्यत्र निमित्तं वर्तते अणत्वाय रेफः अतः ततः परतः हिनु इत्यस्य यः नकारः तस्य णत्वं भवति प्रहिणोति इति रूपं तत्र साध्यते इति अत्र कश्चन विशेषः भवति। ततः अग्रे एतद्धातुसन्दर्भे एव कश्चन विशेषः उच्यमानः वर्तते।
तत्र अग्रे अत्र सूत्रं वर्तते। आदौ लटः सर्वाणि रूपाणि वदामः। हिनोति, हिनुतः, हिन्वन्ति, हिनोषि, हिनुतः, हिनुथ, हिनोमि, हिन्वः, हिन्वः, हिनुमः, हिन्मः, इमानि रूपाणि भवन्ति। समीचीनं। ततः लिट् अग्रे भवति, परन्तु नाम जिघाय इति लक्ष्यमस्ति, परन्तु तत्र कश्चन विशेषः अस्ति। तदर्थं सूत्रमुच्यते हेरचङि इति। अत्र हेः इति षष्ठीविभक्तेः एकवचनं भवति। अचङि इति द्वितीयं पदं भवति, सप्तम्यन्तं भवति। न चङ अच, क्षन्तव्यः, न चङ अचङ, तस्मिन् अचङि एवं विग्रहो भवति। ततः प्रकृतसूत्रं प्रति किं किम् अनुवर्तते इति द्रष्टव्यं। व्याख्याता कथयति चजोः, अर्थात् चजोः कुघण्यतोः इति सूत्रात् कुग्रहणम् अनुवर्तते। अभ्यासाच्च इत्यतः अभ्यासात् इति। हो हन्ते ऋणन्येषु इत्यतः ह इति षष्ठ्यन्तम् अनुवर्तते। तदाह अभ्यासात् परस्य मूले द्रष्टव्यम्। अभ्यासात् परस्य हिनोः, हिनोतेः हस्य कुत्वं स्यात्, न तु चङि। चङि परतः तु इदं कार्यं तावत् न भवति इति अस्माभिः स्मर्तव्यम्। सम्यक् तत्र रूपं साध्यते। जिघाया इति किमुक्तं सूत्रे? अभ्यासात् परस्य हिनोतेः हस्य कुत्वं स्यात्। हिहि अ, हिहै अ, हिहाय अ, अभ्यासकार्यं झिहाय अ, चर्तुं जिहाय अ, नाम कुहोश्चुः अभ्यासे चर्चति। ततः हेरचङि कुत्वं जिघाया इति रूपं तत्र सिद्धं भवति। सम्यक्। अग्रिम अन्यानि रूपाणि, नाम अस्मिन्नेव लकारे अन्यानि रूपाणि। तत्र जिघाय जिघ्यतुः जिघ्युः, जिघयथ जिघ्यथ जिघ्यतुः जिघ्य, जिघाय जिघय जिघ्यव जिघ्यम। लुटि हेता हेतारौ हेतारः, हेतासि हेतास्थः हेतास्थः, हेतास्मि हेतास्वः हेतास्मः इति इमानि रूपाणि भवन्ति। सम्यक्। लृटि हेष्यति हेष्यतः हेष्यन्ति, हेष्यसि हेष्यथः हेष्यथः, हेष्यामि हेष्यावः हेष्यामः। लोटि हिनुतात् नैव, हिनोतु हिनुतात् हिनुतां हिन्वन्तु, हिनु हिनुतात् हिनुतं हिनुता, हिनवानि हिन्वाव हिन्वाम। लङि अहिनोत् अहिनुताम् अहिन्वन्, अहिनोः अहिनुतम् अहिनुता, अहिनवम् अहिनुव अहिन्व, अहिनुम अहिन्म। विधिलिङि हिनुयात् हिनुयातां हिनुयुः, हिनुयाः हिनुयातं हिनुयात, हिनुयां हिनुयाव हिनुयाम। आशीर्लिङि हियात् हियास्तां हियासुः, हियाः हियास्तं हियास्त, हियासं हियास्व हियास्म। लुङि अहैषीत् अहैष्टाम् अहैषुः, अहैषीः अहैष्टम् अहैष्ट, अहैषम् अहैष्व अहैष्म। समीचीनं। ततः आम्, लृङ्लकारः अग्रे भवति। तदीयानि रूपाणि अत्र द्रष्टव्यानि सन्ति। अहेष्यत् अहेष्यताम् अहेष्यन्, अहेष्यः अहेष्यतम् अहेष्यत, अहेष्यम् अहेष्याव अहेष्याम इति इमानि भवन्ति रूपाणि लृङि अपि च अस्य धातोः।
समीचीनम्। अधुना अग्रिमः धातुः द्रष्टव्यः। व्याख्याता कथयति व्याख्याता तु हेरचङि अस्तु जिघाय जिघितु जिघित जिघेत जिघिव अस्तु। सः तु अग्रिममेव धातुं कथयति। वयं मूले तावत् अग्रिमः यः धातुः अस्ति तद्विषये चर्चां कुर्मः। मूले धातुः वर्तते पृप्रीतौ इति। प्रीत्यर्थकः भवत्ययं धातुः। तत्र प्रणोति पर्ता इति रूपद्वयं मूले प्रदत्तं वर्तते। अन्यानि रूपाणि वयं वदामः। प्रणोति प्रणुतः प्रणुवन्ति अणत्वं सर्वत्र समर्थव्यम्। एवं प्रणोषि प्रणुतः प्रणुतः प्रणोमि प्रणुवः प्रणुवः प्रणुमः प्रणुमः। सम्यक्। ततः लिटि पपार पप्रतुः पप्रुः पपरिथ पप्रथुः पप्र पपार पपर पप्रिव पप्रिम। लुटि पर्ता पर्तारो पर्तारः पर्तासि पर्तास्थः पर्तास्थ पर्तास्मि पर्तास्वः पर्तास्मः। लृटि परिष्यति परिष्यतः परिष्यन्ति परिष्यसि परिष्यतः परिष्यथः परिष्यामि परिष्यावः परिष्यामः। लोटि प्रणोतु प्रणुतात् प्रणुतां प्रणुवन्तु प्रणु प्रणुतात् प्रणुतं प्रणुत प्रणवानि प्रणवाव प्रणवाम। लङि अप्रणोत् अप्रणुताम् अप्रणवन् अप्रणोः अप्रणुतम् अप्रणुता अप्रणवम् अप्रणुव अप्रणुव अप्रणुम अप्रणुम इति इमानि रूपाणि भवन्ति। विधिलिङि प्रणुयात् प्रणुयातां प्रणुयुः प्रणुयाः प्रणुयातं प्रणुयात प्रणुयां प्रणुयाव प्रणुयाम। आशीलिङि प्रियात् प्रियास्तां प्रियासुः प्रियाः प्रियास्तं प्रियास्त प्रियासं प्रियास्व प्रियास्म। समीचीनम्। लुङि अपार्षीत् अपार्ष्टाम् अपार्षुः अपार्षीः अपार्ष्टम् अपार्ष्ट अपार्षम् अपार्ष्व अपार्ष्म। आशीलिङि क्षन्तव्यः। लृङि अपरिष्यत् अपरिष्यताम् अपरिष्यन् अपरिष्यः अपरिष्यतम् अपरिष्यत अपरिष्यम् अपरिष्याव अपरिष्याम इति इमानि रूपाणि अत्र भवन्ति। समीचीनम्। अस्तु। ततः अग्रे अग्रिमः धातुः अस्माभिः द्रष्टव्यः। अग्रे धातुः भवति स्पृ इति। एतद्धातुसम्बद्धाः तत्र प्रयोगः नाम सम्बद्धानि रूपाणि वक्तव्यानि। स्पृ इति मूले उच्यते स्पृ प्रीतिपालनयोः। अग्रे च उच्यते प्रीतिचलनयोः इत्यन्ये चलनं जीवनम् इति स्वामी स्पृणोति पस्पारा इति रूपद्वयं दत्तं। सम्यक्। तर्हि स्पृणोति स्पृणुतः स्पृण्वन्ति स्पृणोषि स्पृणुतः स्पृणुधः स्पृणोमि स्पृणुवः स्पृण्वः स्पृणुमः स्पृण्मः। समीचीनम्। लिटि पस्पार पस्परतुः पस्परुः पस्परिथ पस्परथुः पस्पर पस्पार पस्पर पस्परिव पस्परिम। एवं खलु। लुटि स्पर्ता स्पर्तारु स्पर्तारः स्पर्तासि स्पर्तास्थः स्पर्तास्थ स्पर्तास्मि स्पर्तास्वः स्पर्तास्मः। लृटि स्परिष्यति स्परिष्यतः स्परिष्यन्ति स्परिष्यसि स्परिष्यथः स्परिष्यथः स्परिष्यतः स्परिष्यन्ति। मध्यमपुरुषे स्परिष्यसि स्परिष्यथः स्परिष्यथ स्परिष्यामि स्परिष्यावः स्परिष्यामः। लोटि स्पृणोतु स्पृणुतात् स्पृणुतां स्पृण्वन्तु स्पृणु स्पृणुतात् स्पृणुतं स्पृणुता। एवं खलु। स्पृणवानि स्पृणवाव स्पृणवाम। लङि अस्पृणोत् अस्पृणुताम् अस्पृण्वन्
अस्पृणोः अस्पृणुतम् अस्पृणुता अस्पृणवम् अस्पृणुव अस्पृण्व अस्पृणुम अस्पृण्म विधिलिङ्गि स्पृणुयात् स्पृणुयातां स्पृणुयुः स्पृणुयाः स्पृणुयातं स्पृणुयात स्पृणुयां स्पृणुयाव स्पृणुयाम आशीर्लिङ्गि स्पर्यात् स्पर्यास्तां स्पर्यासुः स्पर्याः स्पर्यास्तं स्पर्यास्त स्पर्यासं स्पर्यास्व स्पर्यास्म लुङि अस्पार्षीत् अस्पार्ष्टाम् अस्पार्षुः अस्पार्षीः अस्पार्ष्टम् अस्पार्ष्ट अस्पार्षम् अस्पार्ष्व अस्पार्ष्म समीचीनम् लृङि अस्परिष्यत् अस्परिष्यताम् अस्परिष्यन् अस्परिष्यः अस्पृश्यतम् अस्पृश्यत अस्परिष्यम् अस्परिष्याव अस्परिष्याम इति इमानि रूपाणि तत्र भवन्ति। मूले उच्यते स्मृ इत्येके स्मृणोति कथयति अग्रे च पृणोत्यादयः त्रयोऽपि छान्दसाः इत्याहुः भवतु नाम स्मृ इत्यपि ये कथयन्ति तेषां मते तर्हि कथं रूपाणि स्युः लटि स्मृणोति स्मृणुतः स्मृण्वन्ति स्मृणोषि स्मृणुधः स्मृणुधः स्मृणोमि स्मृणुवः स्मृण्वः स्मृणुमः स्मृण्मः लिटि सस्मार सस्मरतुः सस्मरुः सस्मरिथ सस्मर्थ सस्मरथुः सस्मर सस्मार सस्मर सस्मरिव सस्मरिम लुटि स्मर्ता स्मर्तारो स्मर्तारः स्मर्तासि स्मर्तास्थः स्मर्तास्थ स्मर्तास्मि स्मर्तास्वः स्मर्तास्मः लृटि स्मरिष्यति स्मरिष्यतः स्मरिष्यन्ति स्मरिष्यसि स्मरिष्यथः स्मरिष्यथ स्मरिष्यामि स्मरिष्यावः स्मरिष्यामः लोटि स्मृणोतु स्मृणुतात् स्मृणुतां स्मृण्वन्तु स्मृणु स्मृणुतात् स्मृणुतं स्मृणुत स्मृणवानि स्मृणवाव स्मृणवाम लङि अस्मृणोत् अस्मृणुताम् अस्मृण्वन् अस्मृणोः अस्मृणुतम् अस्मृणुत अस्मृणवम् अस्मृणुव अस्मृण्व अस्मृणुम अस्मृण्म विधिलिङि स्मृणुयात् स्मृणुयातां स्मृणुयुः स्मृणुयाः स्मृणुयातां स्मृणुयात स्मृणुयां स्मृणुयाव स्मृणुयाम आशीर्लिङि स्मर्यात् स्मर्यास्तां स्मर्यासुः स्मर्याः स्मर्यास्तं स्मर्यास्त स्मर्यासं स्मर्यास्व स्मर्यास्म लुङि अस्मार्षीत् अस्मार्ष्टाम् अस्मार्षुः अस्मार्षीः अस्मार्ष्टम् अस्मार्ष्ट अस्मार्षम् अस्मार्ष्व अस्मार्ष्म लृङि अस्मरिष्यत् अस्मरिष्यताम् अस्मरिष्यन् अस्मरिष्यः अस्मरिष्यतम् अस्मरिष्यत अस्मरिष्यम् अस्मरिष्याव अस्मरिष्याम इति इमानि रूपाणि अत्र भवन्ति। अग्रे आप्लुव्याप्तौ इत्यस्ति धातुः अग्रिमः व्याख्याता कथयति अनिट् मूले आप्नोति आप्नुतः इति रूपद्वयम् आप्नुवन्ति इत्यत्र व्याख्याता कथयति संयोगपूर्वकात् हुष्टुमौ सार्वधातुके इति नयण् एवं खलु आप्नुव अस्तु मध्यमपुरुषस्य रूपाणि वदामः आप्नोषि आप्नुतः आप्नुतः आप्नोमि आप्नोमि आप्नुवः आप्नुमः आप्नुवः कथयति संयोगपूर्वकत्वात् लोपश्चास्यान्नत्रस्यामिति नकारलोपविकल्पः इति न इति नोकारलोपविकल्पः उकारलोपविकल्पः नास्ति इति भावः अतः आप्नुवः आप्नुमः इत्येव इति रूपद्वयमेव तत्र भविष्यति इति एतदर्थं मूले एतं विशेषं ध्वनयन् उक्तवान् आप्नुवः इति समीचीनं लिटि आपा आपतुः आपुः आपिथ आपथुः आप आप आपिव आपिम सम्यक् लुटि लुटः एकं रूपं दत्तमस्ति मूले आप्ता अनिट् खलु आप्ता आप्तारौ आप्तारः आप्तासि आप्तास्थः आप्तास्थ आप्तास्मि आप्तास्वः आप्तास्मः इति इमानि रूपाणि भवन्ति
लृटि आप्स्यति आप्स्यतः आप्स्यन्ति आप्स्यसि आप्स्यथः आप्स्यथः आप्स्यामि आप्स्यावः आप्स्यामः लोटि आप्नुतात् आप्नोतु आप्नुताम् आप्नुवन्तु सम्यक् मध्यमपुरुषस्य रूपं मूले कथयति आप्नुहि व्याख्याता तत्र कथयति संयोगपूर्वकत्वादेव उतश्च प्रत्ययात् संयोगपूर्वात् इति हेर्नलुकु एवं खलु अतः आप्नुहि इत्येव रूपम् आप्नुहि आप्नुतात् आप्नुतम् आप्नुत आप्नवानि आप्नवाव आप्नवाम लङि आप्नोत् आप्नुताम् आप्नुवन् आप्नोः आप्नुतम् आप्नुत आप्नुवम् आप्नवम् आप्नुव आप्नुम अत्रापि लोपश्चासेन दर्शयामि संयोगपूर्वकत्वात् न प्रवर्तते इति भावः अस्तु विधिलिङि आप्नुयात् आप्नुयाताम् आप्नुयुः आप्नुयाः आप्नुयातम् आप्नुयात आप्नुयाम् आप्नुयाव आप्नुयाम आशीर्लिङि आप्यात् आप्यास्थम् आप्यासुः आप्याः आप्यास्तम् आप्यास्थ आप्यासम् आप्यास्व आप्यास्म लुङि आपत् आपताम् आपन् व्याख्याता कथयति लृदित्वादङ् इति एवं खलु पुषादिद्युतादिलुदितः प्रश्नेषु लुदित्वात् अङ् एवम् आपतु इति एकं रूपं मूले प्रदत्तं दृश्यते आपतु आपताम् आपन् आपः आपतम् आपत आपम् आपाव आपाम इति लुङि रूपाणि भवन्ति ततः लृङि आप्स्यत् आप्स्यताम् आप्स्यन् आप्स्यः आप्स्यतम् आप्स्यत आप्स्यम् आप्स्याव आप्स्याम इति इमानि अत्र रूपाणि भवन्ति इदानीम् अतीव व्यावहारिकः धातुः वस्तुतः आप् धातुः अपि व्यावहारिकः एव उपसर्गपूर्वकतया कथयामश्चेत् प्राप्नोति इति भवति एवं खलु अग्रे शक्ल् शक्तौ इत्यस्ति धातुः तस्य लुङः एकं रूपं दत्तमस्ति अन्यानि रूपाणि अस्माभिः वक्तव्यानि व्याख्याता कथयति शक्नोति नाम लटः एकं रूपं ददाति शक्नोति शक्नुतः शक्नुवन्ति शक्नोषि शक्नुतः शक्नुतः शक्नोमि शक्नुवः शक्नुमः इतः कानिचन रूपाणि कथयन् अस्ति व्याख्याता शशाकशेकतुः शशक्तशेकिथ शेकिव इति अस्तु सर्वाणि कथयामः शशाकशेकतुः शेकुः अर्थात् तदेव एत्वाभ्यासलोपौ स्मर्तव्यं शेकिथ शेकथुः शेक शशाक शशक शेकिव शेकिम लुटः अपि कथयति व्याख्याता शक्ता शक्ता शक्तारौ शक्तारः शक्तासि शक्तास्थः शक्तास्थ शक्तास्मि शक्तास्वः शक्तास्मः लृटि शक्ष्यति व्याख्याता कथयति शक्ष्यति शक्ष्यतः शक्ष्यन्ति शक्ष्यसि शक्ष्यथः शक्ष्यथ शक्ष्यामि शक्ष्यावः शक्ष्यामः लोटि प्रश्नेपदे शक्नुतात् शक्नो नैव लोट् नास्ति खलु लृटः अनन्तरं सत्यं लोट् एव शक्नोतु शक्नुतात् शक्नुतां शक्नुवन्तु शक्नुहि शक्नुतात् शक्नुतं शक्नुत शक्नवानि शक्नवाव शक्नवाम लङि अशक्नोत् अशक्नुताम् अशक्नुवन् अशक्नोः अशक्नुतम् अशक्नुत अशक्नवम् अशक्नुव अशक्नुम विधिलिङि शक्नुयात् शक्नुयातां शक्नुयुः शक्नुयाः शक्नुयातं शक्नुयात शक्नुयां शक्नुयाव शक्नुयाम आशीर्लिङि शक्यात् शक्यास्तां शक्यासुः शक्याः शक्यास्तं शक्यास्त शक्यासं शक्यासु शक्यास्म व्याख्याता कथयति अशक्त् अशकत् अशकदिति कथयति च लृदित्वादं मूले पुषादिद्युतादिलुदितफरस्मैपदेषु इति व्यवस्थां स्मारयितुं विशेषेण अशकत् इति लुङः प्रयोगं लिखितवान् अस्तु कथं रूपाणि अशकत् अशकताम् अशकन् अशकः अशकतम् अशकत अशकम् अशकाव अशकाम इमानि रूपाणि भवन्ति लृङि अशक्षत् अशक्षताम् अशक्ष्यन्
अशक्ष्यः अशक्षितम् अशक्ष्यत अशक्ष्यम् अशक्ष्याव अशक्ष्याम इति इमानि रूपाणि भवन्ति इति शक्लु इति लुदितः धातोः कश्चन विशेषः पठितः। अग्रे व्याख्याता कथयति राधसाधसंसिद्धौ अनिटौ मूले उच्यते राधसाधसंसिद्धौ कथयति दीर्घाकारत्वात् अत एकलमदेनादेशादेर्लिटिति अप्राप्तावाः अस्तु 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 अयं विषयः पूर्वं क्वचित् पठितः मूलेव स्मृतः परन्तु मूले अथवा व्याख्यायां वा क्वचित् प्रयोजनान्तरं लक्ष्यीकृत्य अयं विशेषः पठितः परन्तु सूत्रं मूले तु अधुनैव पठ्यमानं वर्तते। अस्तु आदौ लटः रूपाणि अत्र कथयामः। राध्नोति राध्नुतः राध्नुवन्ति राध्नोषि राध्नुतः राध्नुतः राध्नोमि राध्नुवः राध्नुमः समीचीनम्। लिटि एव विशेषः उच्यमानः अस्ति। राधो हिंसायां नाम प्रकृते एत्वाभ्यासलोपौ अपेक्षितौ परन्तु अत एकलमदेनादेशादिर्लिटि इत्यनेन अप्राप्तौ कुतः हल्मध्यस्थः अकारः नास्ति आकारः अस्ति अतः भवतु। प्रकृते राधः इति षष्ठीविभक्तेः एकवचनान्तं भवति हिंसायाम् इति सप्तम्यन्तं भवति। प्रकृते संसिद्ध्यर्थे अयं धातुः अस्माभिः पठ्यमानः वर्तते। कथयति व्याख्याता घ्वसोरेद्धावभ्यासलोपश्च इत्यतः एदिति अभ्यासलोप इति च अनुवर्तते। गमहनजनघनकसाम्लोपहङ्गित्यन इत्यतः किति इति अत एकलमदेनादेशादेर्लिटि इत्यतः लिटि इति थर्जसेटि इति सूत्रं च अनुवर्तते। तदाह एत्वेत्यादिना अपरे धतुरिति। अस्तु आदौ सूत्रं पठामः सूत्रार्थं पठामः। एत्वाभ्यासलोपौ स्तः किति लिटि सेटि थलि च एवं खलु थलि च सेटि इत्यपि अनुवर्तते वा न वा। तत्र अपरे धतुः वस्तुतः तत्र अप इति उपसर्गरहितानि रूपाणि आदौ कथयामः। रराधरेधतुः रेधुः रेधितरेधतुः रेधः रराधः रेधिव रेधिम सम्यक्। अपरेधतुः कथयति उपसर्गवशादिह हिंसायां वृत्तिः उपसर्गवशात् हिंसावृत्तिः भवति। कथयति अन्यत्र रराधतुः नाम हिंसार्थः यत्र न भवति तत्र तु रराधरराधतुः रराधुः रराधितरराधतुः रराधर रराधः रराधिव रराधिम इति इमानि रूपाणि भवन्ति। सम्यक्। थल्यविक्रादिनियमान् नित्यमिट् उपदेशे त्वतः इति तप्रकरणादिह न इणनिषेधः तदाह रेधित इति मूले इति लिटि राधधातोः कश्चन विशेषः वर्तते। अपरे धतुः अपरेधुः अपराधः इति शब्दः श्रुतः खलु सः अपूसर्गपूर्वक राधसंसिद्धौ इति धातोः नाम राधितधातोः धातुनैव सिद्ध्यति नाम तत्र हिंसायां वृत्तिः भवति अपि इति उपसर्गपूर्वकतया इति भावः। सम्यक्। ततः अग्रे कथयति राध्येति व्याख्याता कथयति झषस्तथोर्धोधः इति स्थः एषा प्रक्रिया पूर्वं पठिता अस्ति। राद्धा राद्धारौ राद्धारः राद्धासि राद्धास्थः राद्धास्थ राद्धास्मि राद्धास्वः राद्धास्मः त्रुटि रात्स्यति रात्स्यतः रात्स्यन्ति रात्स्यसि रात्स्यतः रात्स्यतः रात्स्यामि रात्स्यावः रात्स्यामः लोटि राध्नोतु राध्नुतात् राध्नुतां राध्नुवन्तु राध्नुतात् राध्नुहि राध्नुतात् राध्नुतं राध्नुत राध्नवानि राध्नवाव राध्नवान लङि अराध्नोत् अराध्नुताम् अराध्नुवन् अराध्नोः अराध्नुतम् अराध्नुत अराध्नवम् अराध्नुव अराध्नुमः विधिनि
राध्नुयात् राध्नुयातां राध्नुयुः राध्नुयाः राध्नुयातं राध्नुयात राध्नुयां राध्नुयाव राध्नुयाम आशीर्लिङ्गि राध्यात् राध्यास्तां राध्यासुः राध्याः राध्यास्तं राध्यास्ता राध्यासं राध्यास्व राध्यास्म इमानि रूपाणि भवन्ति। लुङि अरात्सीत् अराद्धाम् अरात्सुः अरात्सीः अराद्धम् अराद्ध अरात्सम् अरात्स्व अरात्स्म आशीर्लिङ्गि क्षन्तव्यः लृङि अरात्स्यत् अरात्स्यताम् अरात्स्यन् अरात्स्यः अरात्स्यतम् अरात्स्यत अरात्स्यम् अरात्स्याव अरात्स्याम इति इमानि रूपाणि भवन्ति। साधधातुः अपि अस्ति अग्रे, तस्य कानिचन रूपाणि मूले सन्ति, यथा साध्नोत् साद्धा असात्सीत् असाद्धाम् इति, एवं खलु। तत्र एतद्धातोः रूपाणि अपि वदामः। लटि साध्नोति साध्नुतः साध्नुवन्ति साध्नोषि साध्नुतः साध्नुतः साध्नोमि साध्नुवः साध्नुमः। लिटि ससाध ससाधतुः ससाधुः ससाध ससाधतुः ससाधुः ससाधिध ससाधतुः ससाधः ससाध ससाधिव ससाधिम। लुटि साद्धा साद्धारौ साद्धारः साद्धासि साद्धास्थः साद्धास्थः साद्धास्मि साद्धास्वः साद्धास्मः। लटि क्षन्तव्यः लृटि सात्स्यति सात्स्यतः सात्स्यन्ति सात्स्यसि सात्स्यथः सात्स्यथः सात्स्यामि सात्स्यावः सात्स्यामः। लोटि साध्नुतात् साध्नुतो नैव साध्नोतु साध्नुतात् साध्नुतां साध्नुवन्तु साध्नुहि साध्नुतात् साध्नुतं साध्नुत साध्नवानि साध्नवाव साध्नवाम। लङि असाध्नोत् असाध्नुताम् असाध्नुवन् असाध्नोः असाध्नुतम् असाध्नुत असाध्नवम् असाध्नवाव असाध्नवाम। नैव असाध्नवम् असाध्नुव असाध्नुम इति रूपाणि। विधिलिङि साध्नुयात् साध्नुयातां साध्नुयुः साध्नुयाः साध्नुयातं साध्नुयात साध्नुयां साध्नुयाव साध्नुयाम। आशीर्लिङि साध्यात् साध्यास्तां साध्यासुः साध्याः साध्यास्तं साध्यास्त साध्यासं साध्यासु साध्यास्म। लुङि असात्सीत् असाद्धाम् असात्सुः असात्सीः असाद्धम् असाद्ध असात्सम् असात्स्व असात्स्म। लृङि असात्स्यत् असात्स्यताम् असात्स्यन् असात्स्यः असात्स्यतम् असात्स्यत असात्स्यम् असात्स्याव असात्स्याम। सम्यक्। तदनन्तरम् अग्रे धातुः वर्तते। व्याख्याता कथयति मूले उच्यते अथ द्वौ अनुदात्तेतौ द्वौ आत्मनेपदी धातौ पठिष्येते अनुदात्तं यदा आत्मनेपदम्। सम्यक्। अशुव्याप्तौ इति व्याख्याता कथयति। मूले उक्तम् अशुव्याप्तौ सङ्घाते च व्याप्त्यर्थकोऽपि अस्ति, सङ्घातार्थकः नाम समूहार्थकोऽपि वर्तते। सम्यक्। उच्यते ऊदित्वाद् वेट्, अयं धातुः ऊदित्वात् वेट्कत्वं भजते। केन? स्वरति सूति सूयति धून्योदितो वा इति सूत्रेण। अश्नुते मूले एकं रूपं दत्तमस्ति अश्नुते। व्याख्याता कथयति अश्नुवाते अश्नुवते कथयति संयोगपूर्वकत्वात् हुष्णुवो सार्वधातुकिति नयण् अश्नोतेश्च। अस्तु अस्तु अग्रे सूत्रमस्ति, परन्तु आदौ लटः रूपाणि कथयामः। तत्र अश्नुते अश्नुवाते अश्नुवते अश्नुषे अश्नुवाथे अश्नुध्वे अश्नुवे अश्नुवहे अश्नुमहे इति इमानि
रूपाणि अत्र भवन्ति। लिटि अशु इति धातोः विषये कश्चन विशेषः उच्यमानः अस्ति, तं पठामः। तत्र सूत्रं पठ्यते अश्नोतेश्च इति। अश्नोतेः इति षष्ठीविभक्तेः एकवचनान्तं भवति। च इति च अव्ययपदं भवति। व्याख्याता कथयति अत्र लोपोऽभ्यासस्य इत्यतः अभ्यासस्य इत्यनुवर्तते। तस्मान्नुड् इति च, नाम तस्मान्नुड् द्विहल इत्यतः तस्मान्नुड् द्विहल इति च अनुवर्तते। प्रायः तस्मान्नुड् इत्येव अनुवर्तते। तच्छब्देन अत आदेः इति कृतदीर्घः अकारः परामर्श्यते, तदाह दीर्घादिति। सूत्रार्थः तस्मान्नुड् द्विहल इति सूत्रं पूर्वम् अस्माभिः पठितमस्ति, अतः विशेषः नास्ति। सूत्रार्थं पश्यामः। दीर्घात् अभ्यासात् अवर्णात् परस्य नुट् स्यात् इति अस्य सूत्रस्य अयम् अर्थो भवति। सम्यक् नुडागमः आनशे इत्यादीनि रूपाणि भविष्यन्ति। लिटि आनशे आनशाते आनशिरे, आनशिषे आनशाते आनशिद्धे, आनशे आनशिवहे आनशिमहे। ततः व्याख्याता कथयति आनशिषे आनक्षे, मध्यमपुरुषस्य एकवचने वेट्कत्वम्, आनशिवहे आनश्वहे। अस्तु अग्रे। आम्, तत्र लुटः तत्र रूपाणि इट् पक्षे एकानि रूपाणि भविष्यन्ति, अन्यट् पक्षे अपराणि रूपाणि भविष्यन्ति। मूले अशिता इति इट् पक्षे रूपम् एकं प्रदत्तं वर्तते। अशिता, अशितारौ, अशितारः, अशितासि, अशितास्थः, अशितास्थ, अशितास्मि, अशितास्वः, अशितास्मः इति। समीचीनम्। अपि च तदभावपक्षे अष्टा इति रूपं प्रदत्तं वर्तते। व्याख्याता तत्र कथयति व्रश्चादिना शस्य षत्वे ष्टुत्वम्। सम्यक्। अतः अष्टा, अष्टारौ, अष्टारः, अष्टासि, अष्टासे, अष्टासाथे, अष्टासाद्, अष्टाद्वे, अष्टाहे, अष्टास्वहे, अष्टास्महे। अशिता, अशितारौ, अशितारः, अशितासे, अशितासाथे, अशिताद्वे, अशिताहे, अशितास्वेहे, अशितास्महे। आत्मनेपदे एव रूपाणि भवेयुः इति स्मर्तव्यम्। व्याख्याता कथयति विधिलिङ्ग्याः परन्तु लृटि अपि मूले कानिचन रूपाणि दृश्यन्ते। लृटि इटः पक्षे अशिष्यते, अशिष्येते, अशिष्यन्ते, अशिष्यसे, अशिष्येथे, अशिष्यध्वे, अशिष्ये, अशिष्यावहि, अशिष्ये, अशिष्यावहे, अशिष्यामहे। सम्यक्। इडभावपक्षे अक्षते, अक्षयते, अक्षन्ते, अक्षसे, अक्षयथे, अक्षध्वे, अक्षये, अक्षयावहे, अक्षयामहे। ततः विधिलिङि अनेन लोट्लकारः अस्ति खलु अग्रे, तस्य अश्नुताम्, अश्नुवाताम्, अश्नुवताम्, अश्नुष्व, अश्नुवाताम्, अश्नुध्वम्, अश्नवै, अश्नवावहै, अश्नवामहै इति इमानि रूपाणि भवन्ति। लङि आश्नुता, आश्नुवाताम्, आश्नुवत, आश्नुथाः, आश्नुवाताम्, आश्नुध्वम्, आश्नुवि, आश्नुवहि, आश्नुमहि। सम्यक्। विधिलिङि अश्नुवीत, अश्नुवीयाताम्, अश्नुवीरन्, अश्नुवीथाः, अश्नुवीत इति मूले रूपं दत्तमस्ति खलु। व्याख्याता कथयति आशीर्लिङि ऊदित्वाद् इड्विकल्पमत्वाः अक्षीष्ट, एवं खलु। तर्हि अश्नुवीत इति रूपं क्वथ्यं विधिलिङ्लकारे। अस्तु अस्तु, विधिलिङ्गः आदौ वदामि। अश्नुवीत, अश्नुवीयाताम्, अश्नुवीरन्, अश्नुवीः, अश्नुवीथाः, अश्नुवीयाथाम्, अश्नुवीध्वम्, अश्नुवीय, अश्नुवीवहि, अश्नुवीमहि
इति इमानि रूपाणि अत्र भवन्ति। सम्यक्। ततः अग्रे आशीर्लिङ्गकारे अक्षीष्ट नाम इडभावपक्षे अक्षीष्ट अक्षीयास्ताम् अक्षीरन् अक्षीष्ठाः अक्षीयास्ताम् अक्षीध्वम् अक्षीय अक्षीवहि अक्षीमहि। इटः पक्षे अपि रूपं मूले दत्तं वर्तते। अशिशीष्ट व्याख्यातः अत्र किमपि कथयति न, किमपि न कथयति। अस्तु। अशिशीष्ट अशिशीयास्ताम् अशिशीरन् अशिशीष्ठाः अशिशीयास्ताम् अशिशीध्वम् अशिशीय अशिशीवहि अशिशीमहि। इदानीम् अग्रे लुङ् अस्ति। कथयति लुङि सिचः इटपक्षे आह आशिष्टः। मूले आशिष्ट कथं रूपाणि? आशिष्ट आशिषाताम् आशिषत आशिष्ठाः आशिषाथाम् आशिध्वम् आशिषि आशिध्वम् आशिषि आशिष्वहि आशिष्महि। अग्रे कथयति अनिट् पक्षे झलो झलिति सिचो लोपे मत्वा आह आष्ट आष्ट आक्षाताम् इति रूपद्वयम् उक्तमस्ति खलु। आष्ट आक्षाताम् आक्षता आष्ठाः आक्षाताम् आढ्वम् आक्षि आक्ष्वहि आक्ष्महि। इमानि रूपाणि। समीचीनम्। ततः लृङ्लकारः भवति इटः पक्षे आशिष्यत आशिष्येताम् आशिष्यन्त आशिष्यथाः आशिष्येथाम् आशिष्यध्वम् आशिष्ये आशिष्यावहि आशिष्यामहि। इडभावपक्षे आक्षत आक्षेताम् आक्षन्त आक्षथाः आक्षेथाम् आक्षध्वम् आक्षे आक्ष्यावहि आक्ष्यामहि इति इमानि रूपाणि च अत्र भवन्ति। सम्यक्। ततः अग्रे धातुः भवति ष्टिध आस्कन्दने। सम्यक्। आस्कन्दनार्थे अयं धातुः भवति। किं नाम आस्कन्दनम् इति चेत् वधकरणम् अपि एकः अर्थः भवति। कश्चन विवादविशेषोत्पादनमपि आस्कन्दनम् इत्यस्य अर्थः दृश्यते ग्रन्थान्तरेषु। विशेषस्तु कोशे द्रष्टव्यः। व्याख्याता कथयति ष्टिधधातुः शोपदेशः सेट् शोपदेशः सेट् च वर्तते। समीचीनम्। आम्। तस्य स्तिघ्नुते किं रूपं? ष्टिध इति नास्ति खलु, ष्टिघ इति अस्ति किल। ष्टिघ घ घ। अस्तु अस्तु। तर्हि तु स्तिघ्नुते इति लटः रूपं मूले उक्तं वर्तते। सेट् च अयं धातुः वर्तते। स्तिघ्नुते स्तिघ्नुवाते स्तिघ्नुवते स्तिघ्नुषे स्तिघ्नुवाथे स्तिघ्नुध्वे स्तिघ्नुवे स्तिघ्नुवहे स्तिघ्नुमहे इति इमानि रूपाणि भवन्ति। लिटि तत्र मूले तिष्टिघे इति एकं रूपं दत्तमस्ति। अन्यानि रूपाणि कथं नाम तदेव अभ्यासरूपादिकं कृत्वा तिष्टिघे तिष्टिघाते तिष्टिघिरे तिष्टिघिषे तिष्टिघाथे तिष्टिघिध्वे तिष्टिघे तिष्टिघिवहे तिष्टिघिमहे। लुटि स्तेघिता स्तेघितारौ स्तेघितारः स्तेघितासे स्तेघितासाथे स्तेघिताध्वे स्तेघिताहे स्तेघितास्वहे स्तेघितास्महे। लृटि स्तेघिष्यते स्तेघिष्येते स्तेघिष्यन्ते स्तेघिष्यसे स्तेघिष्येथे स्तेघिष्यध्वे स्तेघिष्ये स्तेघिष्यावहे स्तेघिष्यामहे। सम्यक्। लोटि
स्तिघ्नुतां स्तिघ्नुवातां स्तिघ्नुवताम् एवं खलु मध्यमपुरुषे स्तिघ्नुष्व स्तिघ्नुवाथां स्तिघ्नुध्वं स्तिघ्नवै स्तिघ्नवावहै स्तिघ्नवामहि सम्यक् लङि अस्तिघ्नुता अस्तिघ्नुवाताम् अस्तिघ्नुवत अस्तिघ्नुथाः अस्तिघ्नुवाथाम् अस्तिघ्नुवध्वम् अस्तिघ्नुध्वम् अस्तिघ्नुवि अस्तिघ्नुवहि अस्तिघ्नुमहि विधिलिङि स्तिघ्नुवीत स्तिघ्नुवीयातां स्तिघ्नुवीरन् स्तिघ्नुवीथाः स्तिघ्नुवीयाथां स्तिघ्नुवीध्वम् स्तिघ्नुवीय स्तिघ्नुवीवहि स्तिघ्नुवीमहि आशीर्लिङि स्तेघिशीष्ट स्तेघिषीयास्तां स्तेघिषीरन् स्तेघिशीष्ठाः स्तेघिषीयास्थां स्तेघिषीध्वं स्तेघिषीय स्तेघिषीवहि स्तेघिषीमहि लुङि अस्तेघिष्ट अस्तेघिषाताम् अस्तेघिषत अस्तेघिष्ठाः अस्तेघिषाथाम् अस्तेघिध्वम् अस्तेघिषि अस्तेघिष्वहि अस्तेघिष्महि लृङि अस्तेघिष्यत अस्तेघिष्येताम् अस्तेघिष्यन्त अस्तेघिष्यथाः अस्तेघिष्येथाम् अस्तेघिष्यध्वम् अस्तेघिष्ये अस्तेघिष्यावहि अस्तेघिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। समीचीनं। ततः अग्रे अस्माभिः पठनीयं वर्तते। व्याख्याता इङ्गितं करोति आगणम् आगणान्तादिति मूलयुक्तं खलु। अथ आगणान्तात् परस्मैपदिनः नाम इदानीम् इतः आरभ्य नाम अग्रे यः धातुः पठ्यमानः वर्तते तत आरभ्य गणसमाप्तिं यावत् व्याख्याता कथयति स्वादिगणसमाप्तिपर्यन्तमित्यर्थः एवं खलु। अस्तु अग्रे तु इत्युक्तं भवादु इति भाव इति तु अग्रिमम् अग्रे क्वचित् विचारं कुर्वन्नस्ति व्याख्याता। तदग्रे कांश्चन धातून् पठित्वा अस्माभिः ज्ञास्यते। समीचीनं। तत्र आदौ अस्माभिः अग्रिमः धातुः पठनीयः। कथयति तिक् तिग् गतौ च नाम द्वौ धातूस्तः गत्यर्थकौ तत्र आदौ तिक इति भवति तस्य लटि तिक्नोति तिक्नुतः तिक्नुवन्ति तिक्नोषि तिक्नुतः तिक्नुतः तिक्नोमि तिक्नुवः तिक्नुमः संयोगपूर्वात् रूपश्चास्यनादरसमिति मोह इति न प्रवर्तते भावः लिटि तितेक तितिकतुः तितिकुः तितेकिथ तितिकथुः तितिक तितेक तितिकिव तितिकिम लुटि तेकिता तेकितारौ तेकितारः तेकितासि तेकितास्थः तेकितास्थ तेकितास्मि तेकितास्वः तेकितास्मः लृटि तेकिष्यति तेकिष्यतः तेकिष्यन्ति तेकिष्यसि तेकिष्यथः तेकिष्यथः तेकिष्यामि तेकिष्यावः तेकिष्यामः लोटि तिक्नोतु तिक्नुतात् तिक्नुतां तिक्नुवन्तु तिक्नुहि तिक्नुतात् तिक्नुतं तिक्नुत तिक्नवानि तिक्नवाव तिक्नवाम लङि तिक्नो अतिक्नोत् अतिक्नुताम् अतिक्नुवन् अतिक्नोः अतिक्नुतम् अतिक्नुत अतिक्नवम् अतिक्नुव अतिक्नुम विधिलिङि तिक्नुयात् तिक्नुयातां तिक्नुयुः तिक्नुयाः तिक्नुयातं तिक्नुयात तिक्नुयां तिक्नुयाव तिक्नुयाम आशीर्लिङि तिक्यात् तिक्यास्तां तिक्यासुः तिक्याः तिक्यास्तं तिक्यास्थ तिक्यासं तिक्यासु तिक्यास्म लुङि अतेकीत् अतेकिष्टाम् अतेकिषुः अतेकीः अतेकिष्टम् अतेकिष्ट अतेकिषम् अतेकिष्व अतेकिष्म लृङि अतेकिष्यत् अतेकिष्यताम् अतेकिष्यन् अतेकिष्यः अतेकिष्यतम् अतेकिष्यत अतेकिष्यम् अतेकिष्याव अतेकिष्याम इति इमानि रूपाणि तत्र भवन्ति। सम्यक्। अस्तु अद्य तावत् तिक धातुं यावदेव पठामः। तिग् इत्यतः आरभ्य अग्रिमपाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च
तिङन्ते स्वादिप्रकरणस्य अस्य तत्र तृतीयः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।